दिव्येन्दु दिव्य विमाने श्रीमद्वैकुण्ठाख्ये दिव्यरत्नमयानंद मंडपे आधार शक्ति प्रकृति कूर्मानंत धर्माद्यष्टमूर्तिधारितोपरि सहस्रदल परिणित महापद्मस्य पूर्वादीशानान्तदलेषु विमलाद्यष्टभिः परिवृतः कर्णिकोपरि सात्विकादित्रयान्विते तदुपरि अग्निमण्डलादिमण्डलत्रये ऋग्यजुस्सामाधर्वाङ्गिरसान्विते अनेककोटि सूर्यप्रकाश दिव्य सिंहासनस्योपरि प्रतिष्ठितस्य तेजो राशिभिः अखिल जगन्मातृश्रीभूनीलाभिः परिसेव्यमानस्य प्राच्यादिशान पर्यन्तं वासुदेवादिमूर्तिभिस्तेषां शक्तिभिः परिसेव्यमानस्य तद्बहिः आदिवराजाद्यक्तविष्टे विद्येश्वरैः परिसेव्यमानस्य सुदर्शनादि दिव्यायुधधारिभिः परिसेव्यमानस्य तद्बहिः अनन्तगरुड विश्वक्सेनादि नित्यैः परिसेव्यमानस्य द्वाराध्यक्षैः चण्डादिद्वारपालैः परिसेव्यमानस्य तद्बहिः इन्द्राद्यष्टलोकपालैः परिसेव्यमानस्य कुमुदाद्यष्टपार्षदेश्वरैः परिसेव्यमानस्य तद्बहिः परितः पञ्चकालपरायणैः भगवच्छेषकर्मनिष्ठैः सालोक्यादिपदस्थितैः नित्यतृप्तैः परिसेव्यमानस्य अखिल जगत् सृष्टिस्थिति संहारकारणकर्तृभूतस्य वासुदेवस्य शङ्खचक्रगदाशार्ङ्ग कृपाण पञ्चायुधधरस्य दिव्यरत्नखचित केयूरहारनूपुर कौस्तुभमणिकुण्डलमण्डित श्रीदेवदेव